उत्तमचरित्रम् अञ्जामध्यायं देवी धूतसंवादं ऋषुवाचा पुराशुम्भनिशोभाभ्यामसुराभ्यां शचीपते त्रैलोक्यं यज्ञभागश्चा हृदा मदबलाश्रयाल् तावेव सूर्यतां तद्दद्विकारं तदेन्दवं कोभेरमदयाम्यश्च चक्रदेवरुणस्य च तावेव पवनर्धिं च चक्रदुर्वग्निकर्मजा तदो देवानिर्धोधा भ्रष्टराजा पराजिता हृदाधिकराश्रदशाद्धाभ्यां सर्वे निराकृत महासुराभ्यां तां देवी स्वस्मरन्ध्यपराजितां तयास्माकं वरोधत्तो यदा बलसु स्मृता किल भवदां नाशयिष्यामि तर्शनाल्परमापदा इति कृत्वा मधिं देवाहिमवन्दं नगेश्वरं जग्मुस्तत्र ददो देवे विष्णुमायामृदुष्टवो देव ऊजो नमो देवे महादेवे शिवाये सततं नम नम प्रकृते भद्राये नियता प्रणतास्मधाम् रौद्रा नमो निौरे धात्रे नमो नम ज्योत्स्नाये चेन्दुरण सुगा सुद नम कल्याण प्रणदृध सिद्धे कूर्मे नमो नम नैत भूभृद्लक्ष साण्ये ते नमो नम दुर्गाये दुर्गपाराए साराए सर्वकारिणी घाप्ते तदेव कृष्णाय धूम्राय सु नम अति सौम्याद्राय नमो नम नमो जगल देवे देंे नमो नम या देवी सर्वभूतेषु विष्णुमायेदि शब्धिद नमस्तस्य नमो नमः या देवी सर्वभूतेषु विष्णुमायेदिशब्धिद नमस्तस्ये नमो नमः या देवी सर्वभूतेषु विष्णुमायेदि शब्धिद नमस्तस्य नमो नमः या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्ये नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्य नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस् नमस्तस्ये नमो नमः या देवि सर्वभूदेषु क्षुदारूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वभूदेषु छायारूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वभूदेषु शक्तिरूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वभूदेषु तृष्णारूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वभूदेषु क्षान्धिरूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वभूदेषु जातिरूपेण संस्थिता स्थिदा नमस्तस्य नमो नमः या देवि सर्वभूधेषु लज्जारूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वबूधेषु शान्दिरूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वभूधेषु श्रद्धारूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वबूधेषु कान्तिरूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वबूधेषु लक्ष्मीरूपेण संस्थिता नमस्तस्य नमो नमः या देवि सर्वबूधेषु वृत्ति സംസ്ഥിത നമസ്തേ നമോ നമ യാബൂധേഷു സ്മൃതിരുപേണ സംസ്ഥിത നമസ്തേ നമോ നമ യാവിതേഷു ദയാരൂപേണ സംസ്ഥിത നമസ്തേ നമോ നമ യാബൂതേഷു തുിരുപേ സംസ്ഥിത നമസ്തേ നമോ നമ യാബൂധേഷു മാതൃപേ സംസ്തിമസ്തേ നമോ നമ യാവിതേഷു ഭ്രാന്തിരുൂപേണ സംസ്ഥിത നമസ്തേ നമോ നമ ഇന്ദ്രിണമതി श्री नाम किलेशु या बोधेशु सदम तस्य व्याप्ते देवे नमो नमः चित्रोबेर या कृष्ण मेदप्याप्यासिदा जगल नमस्तस्य नमो नमः सुदासुरे पुवा बिष्ट समश्रया दिनेशु सेविदा कायो दुसा न शुभे दुरिश्वरी शुभानि बद्रानि बिहम या सम्रदम जोदधाइते दाबिदे रस्मा बिरिजा शसुरे नमस्यदे या जस्मदाल तक्षणा दिना सर्वाबधो भक्तिनम्रमूर्त भी शुवाजा एवं स्तवाधि युक्तानम देवानाम तत्र पार्वधि स्नादु बभ्यायो तोए जाग्नव्यान्द्र पदबंधना स ब्रवितान सुरासब्धोद्धव विस्तुयते अत्रगा शरीरकोषादस्यास्य सद्भूदा प्रवीचिवा स्तोत्रम मेदल क्रियदेशुंभ दैत्य रात्रिदे देवे समेरे समे देवे समेते समरेणि शुंघेन पराजिता पराजिते आज शरीर को शादीकर्त्सिया पर्वत यंस रामबिगाम कौशिके से समस्तेशुद्ध दो लोगे शुगिये दे तस्यावनर गधा यांदो कुष्णा बोल साबिपार्वती कालिके दे समाक्यादाहिमा जलकदाशयाम तदो तो अम्बिगाम बरं ब्रोबंभि भ्रणाम सुमनोहरम दर्शनं धोमुं दश्याभृत्यो शुंबनि शुंबयो

श्री रत्नमदि चार रंगी द्योदयं दी दिशस्तिशा साद दिश्ट दिरे तेन्द्रा त भवन् दुष्टु मरहति यानि यज्ञानी मन योग वै प्रभो त्रैलोक्यादो माम समस्तानी साम्रधम बाधि देग्रह ऐरावद समाने दो गज रत्नम पुरम धरा पारजाद दर्शयाद श्रवाहया विमानं हंसयुक्ता अंस संयुक्तमेतत् तिष्ठति ते अङ्गणे व्यत्नबोधामिहानेदं यदासीदे तदु अशबुधम् दिदृशा महात्मा सामनी दो धनेश्वरा किंजिल किरीम दद शब्दी मम माला ममला न पंगजा छत्र ते वारुण गेह कांजन श्राविष्टधि सदायां चंदन या पुरा सी प्रजापदे मृत्युरुक्रांतिता नाम शक्तिशा तया हृदा पाशा सलिलराज सेदस्त पिग्रहे निशुंब सेजादशा समस्ता रनजादिया वक्शा पिता शौचे चवाससी एवं दैतेन्द्रयज्ञानि समस्यानि हृतानि ते श्रीरत्नमेशकल्याणि तया अकस्मान्न गृह्यते शुवाजानिशं मे दीवज शुम्बासा तदा चण्डमुण्डयो प्रेषयामास सुग्रीवं दोतं देव्यां हासुरम् इति चेदी च वक्तव्या सा गत्वा वचनान् ममा यदा चा वेदि संप्रीत्या तदा कार्यं तया लघु स तत्र गत्वा यत्रास्ते शैलो देशे अधिशोभनी सा देवीतां तदा प्राह श्लक्षमधरायगिरं दूधोवाजा देवी दैतेश्र दे सुम वस्त्रै लोके परमेश्वरा दूधोहम प्रशितस्ते न वस्सा काशामिहा गतां अव्याधाज्ञ सर्व सर्वासु या सदा देवयूनिशु निर्जि निर्जिदागले दे दैत्यारि सायदा हस्रुनुष्यद मम त्रैलोक्यमगलं मम देवावशानुगा हम सर्वानु पश्नामि प्रदक्प्रद त्रैलोक्यमरर ज्ञानिम वश्यान्यशेषदा तेतेव गजरग्नम जर् ദേവേന്ദ്രവാഹനം സംയം തൽ ം ദേന്ദ്രവാഹനം ക്ഷീരോധമധനോദ്ബുധമ്രവാസ സംൽ പ്രണിപ്പർപ്പം യാതി ജാ ദുഗന്ധേഷു ചത്നഭൂതൂ താതി മയ്യോഭന श्रीरत्नभूदां त्वां देवी लोके मन्यामहे वयं स त्वमास्वानुगागच्छनभुजो वयं वाममानुजं वाशुम्भमुरुविक्रमं भज त्वं चञ्चलापाङ्गिरत्नभूधो आ असी वै यदा पर मधुल प्रवस्यस समालोच सलोचा मलपरीग्रह दाम व्रजा शुवाज तुक्त सा तदा दी गंभीरांध स्मृा जगो दुर्गा भगवधद्राधम दरदे देवी जगल देवीवाजा सत्य मुक्त दया नाद्या किंचिधिम त्रैलोक्यापतिशुंभो निशुंबशाधितादृशा

इमैवं त्वं देवी ब्रूवि ममाग्रदा त्रैलोक्येकमुपां स्तिष्ठेदग्रे शुम्बनि शुम्भयो अन्येषां विधैत्यानां दे सर्वे देवान वैयुधि तिष्ठं देसम्मुखे देवी किं पुनस्त्रैत्वमेकिकाम् निद्राध्यासकला देवास्तदूर्येषा न संयुगे शुम्भादीनं कदं तेषां श्रीप्रयाससि सन्मुखं स त्वं गच्छ मयि वोक्ता पार्श्वं शुम्बनि शुम्बयो केशाकृष्णनिर्धोधा गौरवामागमिष्यसि देव्युवाजा एव मे बलियेषु बानिशुं पश्चादि वीर्यवान् किं करोमि हृदि रामे इदनालोचिता पुरां स त्वं गच्छ मयैवोक्तं यदेतल् सर्वमाधृता तदा पशु असुरेन्द्राय स च युक्तं करोतु यल् इति श्रीमार्कण्डेयपुराणे सावर्णीयमनुन्द्रे देवीमहात्मे देवीदूतसंवादो नाम पञ्चमोऽध्याय देवीदूतसंवादं न अञ्जामध्ययं समाप्तं श्रीमहादेवे नमः